श्रीशनिस्तोत्रम्। नारदुवाच। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्यैमं चकारस्तवमुत्तमं। शिरो मे भास्करः पातु भालं छायासुतोऽवतु। कोटराक्षो दृशौ पातु शिखिकण्ठनिभः श्रुते। घ्राणं मे भीषणः पातु मुखं वलिमुखोऽवतु। स्कन्धौ संवर्तकः पातु भुजौ मे भयदुवतु। शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु। ग्रहराजः कटिं पातु सर्वतो रविनन्दनः। पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः। रक्षामीतां पठे नित्यं शौरिर्नाम बलैर्युतां। सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः। ॐ शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः। शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः। शितिकण्ठनिभूनीलच्छायाहृदयनन्दनः। कालदृष्टिकोटराक्ष स्थूलरोमा बलिमुख। दीर्घो निर्मासगात्रस्तु शुष्को घोरो भयानकः। नीलांशो क्रोधनो रौद्रौ दीर्घश्मश्रुर्जटाधर। मन्दो मन्दगतिः खञ्जस्तप्तः संवर्तको यमः। ग्रहराज कराली च सूर्यपुत्रो रविशशि। कुजो बुधो गुरुकाव्यो भानुज सिंहिकाश्रुतः। केतुर्देवपतिर्बाहो कृतान्तो नैऋतस्तथा। कुशी मरुत्कुबेरश्च ईशानः सुर आत्मभू। विष्णुहरो गणपतिः कुमारः काम ईश्वरः। कर्ता हर्ता पालयिता राज्यः राज्यदायकः। छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः। क्रूरकर्मविधाता च सर्वकर्मावरोधकः। तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः। ग्रहपीडाहरः शान्तो नक्षत्रेषु ग्रहेश्वरः। स्थिरासनः स्थिरगतिर्महाकायो महाबलः। महाप्रभो महाकालो कालात्मा कालकालकः। आदित्यभयदाता च मृत्युरादित्यनन्दनः। शतभिदृक्षदयिता त्रयोदशी तिथिप्रियः। तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः। योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभु। शमीपुष्पप्रियः श्यामस्त्रैलोक्ये भयदायकः। नीलवासा क्रियासिन्धुर्नीलाञ्जनचयच्छविः। सर्वरोगहरो देवः सिद्धो देवगणस्तुतः। अष्टोत्तरशतं नाम्ना शौरेश्छायासुतस्य यः। पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं। कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यस्तवं सदा। विशेषतः शनिदिने पीडा तस्य विनश्यति। जन्मलग्ने स्थिरवापि गोचरे क्रूरराशिगे। दशासु सौगते शौरैस्तदास्तवमिमं पठेत्। पूजयेद्य शनिं भक्त्या शमीपुष्पाक्षताम्बरैः। विधाय लोहप्रतिमां नरो दुःखाद्विमुच्यते। बाधा चान्यग्रहाणां च यः पठेत् तस्य नश्यते। भीतो भयाद्विमुच्येत बद्धो मुच्येत बन्धनात्। रोगी रोगाद्विमुच्येत नरस्तवमिमं पठेत्। पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः। स्तवं निशम्य पार्थस्य प्रत्यक्षो भूशनैश्चरः। दत्त्वा राज्ञे वरं कामं शनिश्चान्तर्दधे तदा। नारदुवाच। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्यैमं चकारस्तवमुत्तमं। शिरो मे भास्करः पातु भालं छायासुतोऽवतु। कोटराक्षो दृशौ पातु शिखिकण्ठनिभः श्रुते। घ्राणं मे भीषणः पातु मुखं वलिमुखोऽवतु। स्कन्धौ संवर्तकः पातु भुजौ मे भयदुवतु। शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु। ग्रहराजः कटिं पातु सर्वतो रविनन्दनः। पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः। रक्षामीतां पठे नित्यं शौरिर्नाम बलैर्युतां। सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः। ॐ शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः। शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः। शितिकण्ठनिभूनीलच्छायाहृदयनन्दनः। कालदृष्टिकोटराक्ष स्थूलरोमा बलिमुख। दीर्घो निर्मासगात्रस्तु शुष्को घोरो भयानकः। नीलांशो क्रोधनो रौद्रौ दीर्घश्मश्रुर्जटाधर।
मंदो मंदगतिः खंजस्तप्तः संवर्तको यमः ग्रहराज कराली च सूर्यपुत्रो रवि शशि कुजो बुधो गुरुकाव्यो भानुज सिंहिकाश्रुतः केतुर्देव पतिर्बाहो कृतान्तो नैऋतस्तथा कुशी मरुत्कुबेरश्च ईशान सुर आत्मभू विष्णुहरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्यः राज्यदायकः छायासुत श्यामलांगो धनहर्ता धनप्रद क्रूरकर्म विधाता च सर्वकर्मावरोधक तुष्टो रुष्ट कामरूपः कामदोरभिनन्दनः ग्रहपीडाहर शान्तो नक्षत्रेषु ग्रहेश्वर स्थिरासन स्थिरगतिर्महाकायो महाबल महाप्रभो महाकाल कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिदृक्षदयिता त्रयोदशी तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभु शमीपुष्पप्रियः श्यामस्त्रैलोक्ये भयदायकः नीलवासा क्रियासिन्धुर्नीलाञ्जनचयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्ना सौरेच्छायासु तस्य पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यस्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थिरवापि गोचरे क्रूरराशिगे दशासु सौगते सौरैस्तदास्तवमिमं पठेत् पूजयेद्य शनिं भक्त्या शमीपुष्पाक्षताम्बरै विधाय लोहप्रतिमां नरो दुःखाद्विमुच्यते बाधा चान्यग्रहाणां च यः पठेत् तस्य नश्यते भीतो भयाद्विमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगाद्विमुच्येत नरस्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः स्तवं निशम्य पार्थस्य प्रत्यक्षो भूषणेश्वरः दत्त्वा राज्ञे वरं कामं शनिश्चान्तर्दधे तदा नारदुवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्यैमं चकारस्तवमुत्तमं शिरो मे भास्करः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखिकण्ठनिभः श्रुते घ्राणं मे भीषणः पातु मुखं वलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतोरभिनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामीतां पठे नित्यं शौरिर्नां बलैर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः ॐ शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शितिकण्ठनिभूनीलच्छाया हृदयनन्दनः कालदृष्टिकोटराक्ष स्थूलरोमा बलिमुख दीर्घो निर्मासगात्रस्तु शुष्को घोरो भयानकः नीलांशु क्रोधनो रौद्रौ दीर्घश्मश्रुर्जटाधर मन्दो मन्दगतिः खञ्जस्तप्तः संवर्तको यमः ग्रहराज कराली च सूर्यपुत्रो रवि शशि कुजो बुधो गुरुकाव्यो भानुज सिंहिकाश्रुतः केतुर्देव पतिर्बाहो कृतान्तो नैऋतस्तथा कुशी मरुत्कुबेरश्च ईशान सुर आत्मभू विष्णुहरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्यः राज्यदायकः छायासुत श्यामलांगो धनहर्ता धनप्रद क्रूरकर्म विधाता च सर्वकर्मावरोधक तुष्टो रुष्ट कामरूपः कामदोरभिनन्दनः ग्रहपीडाहर शान्तो नक्षत्रेषु ग्रहेश्वर स्थिरासन स्थिरगतिर्महाकायो महाबल महाप्रभो महाकाल कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिदृक्षदयिता त्रयोदशी तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभु शमीपुष्पप्रियः श्यामस्त्रैलोक्ये भयदायकः नीलवासा क्रियासिन्धुर्नीलाञ्जनचयच्छविः
सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्ना शौर्यच्छायासु तस्य यः पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यस्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थिरवापि गोचरे क्रूरराशिगे दशासु सौगते शौरैस्तदास्तवमिमं पठेत् पूजयेद्य शनिं भक्त्या शमीपुष्पाक्षताम्बरै विधाय लोहप्रतिमां नरो दुःखाद्विमुच्यते बाधा चान्यग्रहाणां च यः पठेत् तस्य नश्यते भीतो भयाद्विमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगाद्विमुच्येत नरस्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः स्तवं निशम्य पार्थस्य प्रत्यक्षो भूशनैश्वरः दत्त्वा राज्ञे वरं कामं शनिश्चान्तर्दधे तदा। नारदुवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमं शिरो मे भास्करः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखिकण्ठनिभः श्रुते घ्राणं मे भीषणः पातु मुखं वलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु शौर्यर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामीतां पठे नित्यं शौर्येर्नाम बलैर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः। ॐ शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शितिकण्ठनिभूनीलच्छायाहृदयनन्दनः कालदृष्टिकोटराक्ष स्थूलरोमा बलिमुख दीर्घो निर्मासगात्रस्तु शुष्को घोरो भयानकः नीलांशो क्रोधनो रौद्रो दीर्घश्मश्रुर्जटाधर मन्दो मन्दगतिः खञ्जस्तप्तः संवर्तको यमः ग्रहराज कराली च सूर्यपुत्रो रविशशि कुजो बुधो गुरुकाव्यो भानुज सिंहिकाश्रुतः केतुर्देवपतिर्बाहो कृतान्तो नैऋतस्तथा कुशीमरुत्कुबेरश्च ईशानः सुर आत्मभू विष्णुहरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्यः राज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरकर्मविधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु ग्रहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलो महाप्रभो महाकालो कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिदृक्षदयिता त्रयोदशी तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभु शमीपुष्पप्रियः श्यामस्त्रैलोक्ये भयदायकः नीलवासा क्रियासिन्धुर्नीलाञ्जनचयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्ना शौर्यच्छायासु तस्य यः पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यस्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थिरवापि गोचरे क्रूरराशिगे दशासु सौगते शौरैस्तदास्तवमिमं पठेत् पूजयेद्य शनिं भक्त्या शमीपुष्पाक्षताम्बरै विधाय लोहप्रतिमां नरो दुःखाद्विमुच्यते बाधा चान्यग्रहाणां च यः पठेत् तस्य नश्यते भीतो भयाद्विमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगाद्विमुच्येत नरस्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः स्तवं निशम्य पार्थस्य प्रत्यक्षो भूशनैश्वरः दत्त्वा राज्ञे वरं कामं शनिश्चान्तर्दधे तदा। नारदुवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमं शिरो मे भास्करः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु
शिखिकण्ठनिव श्रुते घ्राणं मे भीषण पातु मुखं वलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदुवतु शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतोरविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामीतां पठे नित्यं शौरिर्नां बलैर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः। ॐ शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शितिकण्ठनिभूनीलच्छाया हृदयनन्दनः कालदृष्टिकोटराक्ष स्थूलरोमा बलिमुख दीर्घो निर्मासगात्रस्तु शुष्को घोरो भयानकः नीलांशो क्रोधनो रौद्रो दीर्घश्मश्रुर्जटाधर मन्दो मन्दगतिः खञ्जस्तप्तः संवर्तको यमः ग्रहराज कराली च सूर्यपुत्रो रविशशि कुजो बुधो गुरुकाव्यो भानुज सिंहिकाश्रुतः केतुर्देवपतिर्बाहो कृतान्तो नैऋतस्तथा कुशीमरुत्कुबेरश्च ईशानसुर आत्मभू विष्णुहरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्यः राज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरकर्मविधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदोरविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु ग्रहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलो महाप्रभो महाकालो कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिदृक्षदयिता त्रयोदशी तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभु शमीपुष्पप्रियः श्यामस्त्रैलोक्ये भयदायकः नीलवासा क्रियासिन्धुर्नीलाञ्जनचयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्ना शौरेश्छायासु तस्य पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यस्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थिरवापि गोचरे क्रूरराशिगे दशासु सौगते शौरैस्तदास्तवमिमं पठेत् पूजयेद्य शनिं भक्त्या शमीपुष्पाक्षताम्बरैः विधाय लोहप्रतिमां नरो दुःखाद्विमुच्यते बाधा चान्यग्रहाणां च यः पठेत् तस्य नश्यते भीतो भयाद्विमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगाद्विमुच्येत नरस्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः स्तवं निशम्य पार्थस्य प्रत्यक्षो भूशनैश्चरः दत्त्वा राज्ञे वरं कामं शनिश्चान्तर्दधे तदा।